एकचत्वारिंशः सर्गः सर्गं 41 अशोकवनभञ्जनम्। स च वाग्भिः प्रशस्ताभिः गमिष्यन् पूजितस्तया तस्माद्देशादपक्रम्य चिन्तयामास वानरः अल्पशेषमिदं कार्यं दृष्टेयमसिते क्षणा त्रीनुपायानतिक्रम्य चतुर्थ इव दृश्यते न सामरक्षः सुगुणाय कल्पते न दानमर्थोपचितेषु युज्यते न भेदसाध्या बलदर्पिता जनाः पराक्रमस्त्वेव ममेह रोचते न चास्य कार्यस्य पराक्रमादृते विनिश्चयः कश्चिदिहोपपद्यते हतप्रवीरा हिरणे हि राक्षसाः कथञ्चिदीयुर्यदिहाद्यमार्ध्वम् कार्ये कर्मणि निर्दिष्टे यो बहून्यपि साधयेत् पूर्वकार्याविरोधेन सकार्यं कर्तुमर्हति न ह्येकः साधको हेतुः स्वल्पस्यापीह कर्मणः यो ह्यर्थं बहुधा वेद स समर्थोऽर्थसाधने इहैव तावत् कृतनिश्चयो ह्यहं यदि व्रजेयं प्लवगेश्वरालयम् परात्मसम्मर्दविशेषतत्त्ववित् ततः कृतं स्यान् मम भर्तृशासनम् कथं नु खल्वद्य भवेत् सुखागतं प्रसह्य युद्धं मम राक्षसैः सह तथैव खल्वात्मबलं च सारवत् समानयेन्मां च रणे दशाननः ततः समासाद्य रणे दशाननम् समन्त्रिवर्गं सबलप्रयायिनं हृदि स्थितं तस्य मतं बलं च वै सुखेन मत्वाहमितः पुनर्व्रजे इदमस्य नृशंसस्य नन्दनोपममुत्तमं वनं नेत्रमनःकान्तं नानाद्रुमलतायुतम् इदं विध्वंसयिष्यामि शुष्कं वनमिवानलः अस्मिन् भग्ने ततः कोपं करिष्यति दशाननः ततो महत्साश्वमहारथद्विपं बलं समादेक्ष्यति राक्षसाधिपः त्रिशूलकालायसपट्टसायुधं ततो महद्युद्धमिदं भविष्यति अहं तु तैः संयति चण्डविक्रमैः समेत्य रक्षोभिरसह्य विक्रमः निहत्य तद्रावणचोदितं बलं सुखं गमिष्यामि कपीश्वरालयम् ततो मारुतवत्क्रुद्धो मारुतिर्भीमविक्रमः ऊरुवेगेन महता द्रुमान् क्षेप्तुमथारभत ततस्तु हनुमान् वीरो बभञ्ज प्रमदावनं मत्तद्विजसमाघुष्टं नानाद्रुमलतायुतं तद्वनं मथितैर्वृक्षैः भिन्नैश्च सलिलाशयैः चूर्णितैः पर्वताग्रैश्च बभूवा प्रियदर्शनम् नानाशकुन्तविरुतैः प्रभिन्नैः सलिलाशयैः ताम्रैः किसलयैः क्लान्तैः क्लान्तद्रुमलतायुतं न बभौ तद्वनं तत्र दावानलहतं यथा व्याकुलावरणारेजुः विह्वला इव तालताः लतागृहैश्चित्रगृहैश्च नाशितैः महोरगैर्व्यालमृगैश्च निर्धुतैः शिलागृहैरुन्मथितैस्तथा गृहैः प्रनष्टरूपं तदभून्महद्वनम् सा विह्वला शोकलता प्रताना वनस्थली शोकलता प्रताना जाता दशास्य प्रमदावनस्य कपेर्बलाद्धि प्रमदावनस्य सतस्य कृत्वार्थपतेर्महाकपिः महद्व्यलीकं मनसो महात्मनः युयुत्सुरेको बहुभिर्महाबलैः श्रियाज्वलं स्तोरणमास्थितः कपिः इत्याश्रे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 41 सर्गः।